नमो नमः। महाकवि कालिदास विरचित रघुवंश महाकाव्यम द्वितीयः सर्गः। अथ प्रजानामधिप प्रभाते जाया प्रतिग्राहित गन्धमाल्याम् वनाय पीत प्रतिबद्धवत्तां यशोधनो धेनुमृषेर्मुमोच तस्याः पुरन्यासपवित्रपांसोमपांसुलानां धुरिकीर्तनीया मार्गं मनुष्येश्वरधर्मपत्नी श्रुतेरिवार्थं स्मृतिरन्वगच्छत्। निवर्त्य राजा दयितां दयालुस्तां सौरभेयीं सुरभिर्यशोभिः पयोधरीभूतचतुः समुद्रां जुगोपगोरूपधरामिवोर्वीम् व्रतायतेनानुचरेण धेनोः नशेभिशेषोऽप्यनुयायि वर्गः न चान्यतस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनुः प्रसूतिः आस्वादवद्भिः कवलैस्त्रीणां कण्डूयनैर्दंशनिवारणैश्च अव्याहतैः स्वैरगतैः सतस्याः सम्राट् समाराधन तत्परोऽभूत्। स्थितः स्थितामुच्चलितः प्रयातां निषेदुषीमासनबन्धधीरः जलाभिलाषी जलमाददानां छायेव तां भूपतिरन्वगच्छत्। सान्यस्तचिह्नामपि राजलक्ष्मीं तेजो विशेषानुमितां दधानः आसीदनाविष्कृतदानराजेरन्तर्मदावस्थ इव द्विपेन्द्रः लताप्रतानोद्ग्रथितैः सकेशैरधिज्य धन्वा विचचारदावम् रक्षापदेशान्मुनिहोमधेनोर्वन्यान् दुष्टसत्त्वान् विसृष्टपार्श्वानुचरस्य तस्य पार्श्वद्रुमः पाशभृतासमस्य उदीरयामासुरिवोन्मदानाम् आलोकशब्दं वयसां विरावैः मरुत्प्रयोक्ताश्च मरुत्सखाभं तमर्च्यमारादभिवर्तमानम् अवाकिरन्बाललताः प्रसूनैः आचारलाजैरिव पौरकन्याः धनुर्भृतोपस्य दयार्द्रभावम् आख्यातमन्तः करणैर्विशङ्कैः विलोकयन्त्यो वपुरापुरक्षणां प्रकामविस्तारफलं हरिण्यः सकीचकैर्मारुतपूर्णरन्ध्रैः कूजद्भिरापादितं सकृत्यम् शुश्रावकुञ्जेषु यशः स्वमुच्चैरुद्गीयमानं वनदेवताभिः रिक्तिस्तुषारैर्गिरिनिर्झराणाम् अनूकः कम्पितपुष्पगन्धी तमातपक्लान्तमनातपत्रम् आचारपूतं पवनः सिषेवे सशामवृष्ट्यापि विनादवाग्निरासीद्विशेषा फलपुष्पवृद्धिः ऊनं न सत्त्वेष्वधिको बबाधे तस्मिन् वनं गोप्तरिगाहमाने सञ्चारपूतानि दिगन्तराणि कृत्वा दिनान्ते निलयाय गन्तुम् प्रचक्रमे पल्लवरागताम्रा प्रभा पतङ्गस्य मुनेश्च धेनु तां देवतापित्रतिथिक्रियार्थाम् अन्वव्ययौ मध्यमलोकपालः
बभौ च सा तेन सतां मतेन श्रद्धेव साक्षाद्विधिनोपपन्ना सा पल्वलोत्तीर्णवराहयूथान्यावासवृक्षोन्मुखबर्हिणानि ययौ मृगाध्यासितशाद्बलानि श्यामायमानानि वनानि पश्यन् आपेन भारोद्वहनप्रयत्नाद् दृष्टिर्गुरुत्वाद्वपुषो नरेन्द्रः उभाबलं चक्रतुरञ्चिताभ्यां तपोवनावृत्तिपथं गताभ्याम् वसिष्ठधेनोरनुयायिनं तं वावर्तमानं वनिता वनान्तात् पपौ निमेषालसपक्ष्मपङ्क्तिरुपोषिताभ्यामिव लोचनाभ्याम् पुरस्कृता वर्त्मनि पार्थिवेन प्रत्युद्गता पार्थिवधर्मपत्न्या तदन्तरे सा विरराजधेनु दिनक्ष्मपामध्यगतेव सन्ध्या प्रदक्षिणीकृत्य पयस्विनी तां सुदक्षिणा साक्षतपात्रहस्ता प्रणम्य चानर्च विशालमस्याः शृङ्गान्तरं द्वारमिवार्थसिद्धेः वत्सोत्सुकापि स्तिमिता सपर्यां प्रत्यग्रहीत्सेति ननन्दतुस्तौ भक्त्योपपन्नेषु हि तद्विधानां प्रसादचिह्नानि पुरः फलानि गुरुः सदारस्य निपीड्य पादौ समाप्य साध्यं च विधिं दिलीपः दोहावसाने पुनरेव दोग्ध्रीं भेजे भुजोच्छिन्नरिपुर्निशर्णाम् तामन्ति कन्यस्तबलिप्रदीपाम् अन्वास्य गोप्ता गृहिणी सहायः क्रमेण सुप्तामनुसंविवेश सुप्तोत्थितां प्रातरनुदतिष्ठत् इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्तव्यतेयुस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य अन्ये द्युरात्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गङ्गाप्रपातान्तविरूढषष्ठं गौरी गुरोर्गह्वरमाविवेश सा दुष्प्रधर्षा मनसापि हिंस्रैः इत्यदृशोभाप्रहिते क्षणेन अलक्षिताभ्युत्पतनो नृपेण व्रतैः सिंहः किल ताञ्चकर्ष तदीयमाक्रन्दितमार्तसाधोर्गुहानिबद्धप्रतिशब्ददीर्घम् रश्मिष्विवादाय नगेन्द्रसप्तां निवर्तयामास नृपस्य दृष्टिम् पाटलायां गवितस्थिवांसं धनुर्धरः केसरिणं ददर्श अदित्यकायामिव धातुमय्यां लोधद्रुमं सानुमतः प्रफुल्लम् ततो मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य शरं शरण्यः जाताभिषङ्गो नृपतिर्निषङ्गात् उद्धर्तुमैच्छत्प्रसबुद्धतारिः वामेतरस्तस्य करः प्रहर्तुर्नखप्रभाभूषितकङ्कपत्रे सक्ताङ्गुले सायकपुङ्ख एव चित्रार्पितारम्भ इवावतस्थे बाहो प्रतिष्ठम्भ विवृद्धमन्युः अभ्यरणमागस्कृतमस्पृशद्भिः राजास्वतेजोभिरदैहतान्तर्भोगीव मन्त्रौषधिरुद्धवीर्यः अमार्यगृह्यं निगृहीतधेनुर्मनुष्यवाचामनुवंशकेतुम् विस्माययन् विस्मितमात्मवृत्तौ सिंहोरुसत्वं निजगाद सिंहः अलं महीपाल तव श्रमेण प्रयुक्तमाप्यस्त्रिमितो वृथा स्यात्
न पादपोन्मूलन शक्तिरंहः शिलोच्चये मूर्च्छति मारुतस्य कैलासगौरं वृषमारुरुक्षोः पादर्पणानुग्रहपूतपृष्ठम् अवेहि मां किङ्करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम् अमुं पुरः पश्यसि देवदारुं पुत्रीकृतोऽसौ वृषभध्वजेन यो हेमकुम्भस्तननिःसृतानां स्कन्दस्य मातुः पयसां रसज्ञः कण्डूयमानेन कटं कदाचित् वन्यद्विपेनोन्मथिता त्वगस्य अथैनमद्रेस्तनया सुशोच सेनान्यमालीढमिवासुरास्त्रैः तदा प्रभृत्येव वनद्वीपानां त्रासार्थमस्मिन्नहमद्रिकुक्षौ व्यापारिता शूलभृता विधाय सिंहत्वमङ्कागतसत्त्ववृत्ति तस्यालमेषाक्षुधितस्य तृप्त्यै प्रदिष्टकाला परमेश्वरेण उपस्थिता शोणितपारणामे सुरद्विषश्चान्द्रमसि सुधेव सत्त्वं निवर्तस्व विहाय लज्जां गुरोर्भवान् दर्शितशिष्यभक्तिः शस्त्रेण रक्ष्यं यदशक्य रक्षं न तद्यशा शस्त्रिभृतां क्षिणोति इति प्रगल्भं पुरुषाधिराजो मृगाधिराजस्य वचो निशम्य प्रत्याहतास्रो गिरिशप्रभावात् आत्मन्यवज्ञां शिथिलीचकार प्रत्यब्रवीच्चैनमिषु प्रयोगे तत्पूर्वभङ्गे वितथा प्रयत्नः जडीकृतस्त्रम्बकवीक्षणेन वज्रं मुमुक्षुन्निव वज्रपाणिः संहृष्टचेष्टस्य मृगेन्द्रकामं हास्यं वचस्तद्यदहं विवक्षुः अन्तर्गतं प्राणभृतां हि वेद सर्वं भवान् भावमतोऽभिधास्ये मान्यः समे स्थावरजङ्गमानां सर्गस्थिते प्रत्यवहारहेतुः गुरोरपेदं धनमाहिताग्नेन नश्यत् पुरस्तादनुपेक्षणीयम् सत्त्वं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद दिनावसानोत्सुकबालवत्सा विसृज्यतां धेनुरियं महर्षेः अथान्धकारं गिरिगह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन् भूयः स भूतेश्वर पार्श्ववर्ती किञ्चिद्वहस्यार्थपतिं बभाषे एकातपत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहुहातुमिच्छन् विचारमूढः प्रतिभासि मे त्वम् भूतानुकम्पा तव चेदियङ्गौ एका भवेत् स्वस्ति मते त्वदन्ते जीवन् पुनाशस्वदुपप्लवेभ्यः प्रजानाथ पितेव पासि अथैकधेनोरपराधचण्डात् गुरोः कृशानुप्रतिमातिभीषि शक्योऽस्य मन्युर्भवता विनेतुं गाः कोटिशः स्पर्शयता कटोभिः तद्रक्षकल्याणपरम्पराणां भोक्तारमूर्जस्वलमात्मदेहम् महीतलस्पर्शनमात्रभिन्नामृद्धं हि राज्यं पदमेन्द्रमाहुः एतावदुक्त्वा विरते मृगेन्द्रे प्रतिस्वनेनास्य गुहागतेन शिलोच्चयोपेक्षितिपालमुच्चैः प्रीत्या तमेवार्थमभाषतेव निशम्य देवानुचरस्य वाचं मनुष्यदेवः पुनरप्युवाच धेन्वा तदध्यासितकातराक्षा निरीक्ष्यमाणः सुतरां दयालुः
शतात् किल त्रायत इत्युदग्रः क्षत्रस्य शब्दो भुवनेषु रूढः राज्येन किं तद्विपरीतवृत्तेः प्राणैरुपक्रोशमलेमसैर्वा कथं नु शक्योऽनुनयो महर्षेर्विश्राणनाचान्यपयस्विनीनाम् इमामनूनां सुरभैरवेहि रुद्रौजसा तु प्रहृतं त्वया स्याम् एयं स्वदेहार्पणनिष्क्रियेण न्याय्या मया मोचयितुं भवतः न पारणा स्याद्विहता तवैवं भवेदलुप्तश्च मुनिः क्रियार्थः भवान् पीदं परवान् वैति महान् हि यत्नस्तव देवदारौ स्थातुं नियोक्तुर्न हि शक्यमग्रे विनाश्य रक्ष्यं स्वयमक्षतेन किमप्यहिंस्यस्तव चेन्मतोऽहं यशः शरीरे भव मे दयालुः एकान्तविध्वंसिषु मद्विधानां पिण्डेष्वनास्था खलु भौतिकेषु सम्बन्धमाभाषणपूर्वमाहुर्वृत्तासनौ सङ्गतयोर्वनान्ते तद्भूतनाथानुगनार्हसि त्वं सम्बन्धिनो मे प्रणयं विहन्तुम् तथेति गामुक्तवते दिलीपः सद्यः प्रतिष्ठम्भविमुक्तबाहुः तान्यस्तशस्त्रो हरये स्वदेहम् उपानयत्पिण्डमिवामिषस्य तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यता सिंहनिपातमुग्रम् वाङ्मुखस्य परिपुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता उत्तिष्ठ वत्सेत्यमृतायमानं वचो निशम्योत्थितमुत्थितः सन् ददर्श राजा जननीमिव स्वां गामग्रतः प्रसृविणीं न सिंहम् तं विस्मितं धेनुरुवाच साधो मायां मयोद्भाव्य परीक्षितोऽसि ऋषिप्रभावान्मयिनान्तकोऽपि प्रभुः प्रहर्तुं किमुतान्यहिंस्राः भक्त्या गुरौ मयि अनुकम्पया च प्रीतास्मि ते पुत्रवरं वृणीष्व न केवलानां पयसां प्रसूतिम् अवेहिकां कामदुघां प्रसन्नाम् ततः समानीय समानितार्थी हस्तौ स्वहस्ताजितवीरशब्दः वंशस्य कर्तारमनन्तकीर्तिं सुदक्षिणायां तनयं ययाचे सन्तानकामाय तथेति कामं राज्ञे प्रतिश्रुत्य पयस्विनी सा दुग्ध्वा पयः पत्रपुटे मदीयं पुत्रोपभुङ्क्ष्वेति तमादिदेश वत्सस्य होमार्थविधिश्च शेषं ऋषेरनुज्ञामधिगम्य मातः औधस्यमिच्छामि तवोपभोक्तुं संस्थां समूर्व्या इव रक्षितायाः इत्थं क्षितीशेन वसिष्ठधेनुर्विज्ञापिता प्रीततरा बभूव तदन्विता हेमवताच्च कुक्षेः प्रत्याययावाश्रममाश्रमेण तस्याः प्रसन्नेन्दुमुखप्रसादं गुरुर्निपाणां गुरवे निवेद्य प्रहर्षचिह्नानुमितं प्रियायै शशंसवाचा पुनरक्तयेव स नन्दिनीस्तन्यमनिन्दितात्मा सद्वत्सलो वत्सहुतावशेषम् पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशो मूर्तमिवातितृष्णः प्रातर्यथोक्तव्रतपारणान्ते प्रास्थानिकं स्वस्त्ययनं प्रयुज्य तौ दम्पती स्वां प्रति राजधानीं प्रस्थापयामास वशी वसिष्ठः प्रदक्षिणीकृत्य हुतं हुताशामनन्तरं भर्तुररुन्धतीं च धेनुं सवत्सां च नृपः प्रतस्थे सन्मङ्गलोदग्रतरप्रभावः
श्रोताभिरामध्वनिना रथेन सधर्मपत्नी सहिता सहिष्णुः ययावनुद्घातसुखेन मार्गं स्वनेव पूर्णेन मनोरथेन समाहितोत्तुक्त्यमदर्शनेन प्रजार्थव्रतकर्षिताङ्गम् नेत्रैः पपुस्तृप्तिमनाप्नुवद्भिर्नवोदयं नाथमिवौषधीनाम् पुरन्दरश्रीः पुरमुत्पताकं प्रविश्य पौरेरभिनन्द्यमानः भुजे भुजङ्गेन्द्रसमानसारे भूयः स भूमिर्धुरमाससञ्ज अथ नयनसमुत्थं ज्योतिरत्रेरिवद्यौः सुरसरिदिवतेजो वह्निनिष्ठ्यूतमैषम् नरपतिकुलभूत्यै गर्भमाधत्तराज्ञी गुरभिरभिनिविष्टं लोकपालानुभावैः। इति रघुवंशे महाकाव्ये कविश्रीकालिदासकृतौ नन्दिनीवरप्रदानं नाम द्वितीयः सर्गः।